श्रीमत वाल्मीकि रामायणम युद्धकाण्डम एकाशीतितमः सर्गः विज्ञायतु मनस्तस्य राघवस्य महात्मन सनिवृत्तयाह वात् स्वात् प्रविवेश पर अपुरं ततः सोनुस्मृत्य वधं तेषां राक्षसानम क्रोधतां शूरो निर्जगा मातरावणिः सपश्चिमेण द्वारेण निर्ययौ राक्षसै वृतः इन्द्रजित् सुमहावीर्यः प्रौलत्स्यो देवकण्टकः इन्द्रजित्तुततो दृष्ट्वा भ्रातरो रामलक्ष्मणौ रणायात्युद्धतौ वीरो मायां प्रादुष्करो तदा इन्द्रजित्तुरते स्थाप्य सीतां मायामयीं तदा बलेन महता वृत्य तस्याहनार्थं च मोहनार्थं तु सर्वेषां बुद्धिं कृत्वा सुदुर्मतिः हन्तुं सीतां व्यवसितो वानराभिमुखो ययौ तं दृष्ट्वा त्वमिनि त्वभिनिर्यान्तं सर्वे ते का उत्पेतुरभिसंक्रुद्धा शिलाहस्तायुयुत्सवः हनुमान् पुरतस्तेषां हनुमान् पुरतस्तेषां हनुमान जगामकपिकुञ्जरः प्रगृह्य सुमहच्छृङ्गं पर्वतस्य दुरासदं सददर्श हतानन्दां सीतामिन्द्रजितो रते एकविशे एकवे दीनाम् उपवासकृशाननाम्

दृष्टा तेन दृष्टे तेनाजन कामजा दृष्टा ही जनकात्मज अब्रवीता तपस्वीनी दृष्ट रतस्थिता दीना राक्षसेंद्र सुप्रिता किं समित मैसे चिंत चिंत स महाकपी सह

अब्रवी परुषं वाक्यं क्रोधात् रक्षोदिपात्मजं धरात्मन्ना दुरात्मन्नात्मनाशाय केशपक्षे परामृशः ब्रह्मर्षीणां कुले जातो राक्षसीं योनिमाश्रितः दिग्त्वां पापसमाचारां यस्यते ते मतिरीदृशी नृशं सानार्य दुर्वृत्त क्षुद्र पापराक्रम अना येदृश कर्म घृण निर्घृण चुता गृह्य गृह राजमस्ता च मैथि कि तवशा परा दंसी निर्दय

भ्यधावत् सुसं क्रुद्धो राक्षसेन्द्रसुतं प्रति आपतन्तं महावीर्यं तदनीकं व नौकसां राक्षसां मणि अनीकेन न्यवारयत् सतां बाणसहस्रेण विक्षोभ्य हरिवाहिनीं हनुमन्तं हरिश्रेष्ठम् इन्द्रजि

अमित्राणां यच्छ कर्तव्यमेव तत् तमेव मुक्त्वा रुदतीं सीतां मायामयि मयिं मै, च तां शितधारेण खड्गेन निजद्घान्द्रजि स्वयं यज्ञोपवीतमार्गेण छिन्नातेन तपस्विनी

तामिंद्रजित हत्वा हनुमंत मुवाचः माया रामस्य पश्ये माम् प्रियम् शस्त्र येशा विशस्ता वैदेहि निष्पलोच वह परिश्रमा ततः कट्गे महता हत्वा तामिंद्रजित जित स्वयं हृष्टस्सरतमास्ताय ननादच महास्वनम् वानर शुश्रुव शब, शब्दम मधुरे प्रत्यवस्तिता व्यादितास्यस्य नदत अनदत तद्दुर्गम तदा तु सीता विनहत्य दुर्मतिः प्रहृष्ट चेता सब भूव तं ऋष्टरूपं समुदी वानरा इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये युद्धकाण्डे एकाशीतितमः सर्गः